सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं द्वितीय स्कन्धः नवमो अध्यायः 9th chapter श्री शुक उवाच आत्ममायामृते राजन् परस्यानुभवात्मनः न घटेतार्थसम्बन्धः स्वप्नद्रष्टुरिवाञ्जसा बहुरूपैवा भाति मायया बहुरूपया रममाणो गुणेष्वस्य ममाहम् इति मन्यते यर्हि वावमहिम्नि स्वे परस्मिन् कालमाययोः रमेत गतसम्मोहः त्यक्त्वोधास्ते तदोभयम् आत्मतत्त्वविशुद्ध्यर्थं यदाह भगवान् ऋतं ब्रह्मणे दर्शयन् रूपम् अव्यलीकवृत्तादृतः सादिदेवो जगतां परो गुरुः स्वधिष्ण्यमास्ताय सिसृक्षय ऐक्षत तां नाद्यगज्जदृशमत्र सम्मतां प्रपञ्चनिर्माणविधेयया भवेत् स चिन्तयन् त्वयक्षरम् एकदाम्बसि उपाश्रुणोद्भिर्गतितं वचो विभुः स्पर्शेषु यत् षोडशम् एकविंशं निष्किञ्चनानां नृपयद्धनं विदुः निशम्य तद्वक्तृतिदृक्षयाधिशो विलोक्य तत्रान्यथा पश्यमानः स्वदेष्ण्यमास्ताय विमृश्य तद्विदं तपस्युपादिष्ट इव दधे मनः दिव्यं सहस्राब्धममोघदर्शनो जितानिलात्मविजितो भयेन्द्रियः अतप्यतस्मात् किल लोकतापनं तपस्तपीयान् तपतां समाहितः तस्मै स्वलोकं भगवान् सभाजितः सन्दर्शयामास परं न यत्परं व्यपेतसङ्क्लेशविमोहसाध्वसं स्वदृष्टवद्भिर्विबुधैरभीष्टुतं प्रवर्तते यत्र रजस्तमस्तयोः सत्वं च मिश्रं न च कालविक्रमः न यत्र माया किमुता परे हरेः अनुव्रता यत्र सुरासुरार्चिताः श्यामावधाता शतपत्रलोचनाः पिशङ्गवस्त्रासुरुचः सुपेशसः सर्वे चतुर्बाहव उन्मिषन्मणि प्रवेकनिष्काभरणासुवर्चसः प्रवालवैढूर्यमृणालवर्चसः परिस्फुरत्कुण्डलमौलिमानिनः भ्राजिष्णुभिर्यः परितो विराजते लसद्विमानावलिभिर्महात्मनां विद्योत्तमानः प्रमदोत्तमाद्युभिः सविद्युदभ्रावलिभिर्यता नभः श्रीर्यत्र रूपिण्युरुगाय पादयोः करोति मानं बहुधा विभूतिभिः प्रियङ्कं श्रिताया कुसुमाकरानुगैः विगीयमाना प्रियकर्म गायति ददर्श तत्रा किल सात्वतां पतिं श्रियः पतिं यज्ञपतिं जगत्पतिं सुनन्दनन्द प्रबलार्हणादिभिः स्वपार्षदमुख्यैः परिसेवितं विभुं भृत्यप्रसादाभिमुखं दृगासवं प्रसन्नहासारुणलोचनाननं किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं वक्षसि लक्षितं श्रिया अध्यर्हणीयास्तनमास्थितं परं वृतं चतुष्षोडश पञ्चशक्तिभिः युक्तं बहैस्वैरितरत्र चाध्रुवैः स्वयेव धामन् रममाणम् ईश्वरं तद्धर्षणाह्लादपरिप्लुतान्तरो
हृष्यत्तनुः प्रेमभराश्रुलोचनः ननाम पादाम्बुजमस्य विश्वसृग् यत्पारमहंस्येन पतादिगम्यते तं प्रीयमानं समुपस्थितं तथा प्रजाविसर्गे निजशासनार्हणं बभाष ईश स्मितशोचिषा गिरा प्रियः प्रियं प्रीतमनाः करे स्पृशन् श्रीभगवानुवाच त्वयाहं तोषितः सम्यग् वेदगर्भस्तिसृक्षया चिरं वृतेन तपसा धुस्तोषः कूटयोगिनां वरं वरय भद्रं ते वरेशं माभिवाञ्छितं ब्रह्मन् श्रेयः परिश्रामः पुंसो मद्दर्शनावधिः मनीषितानुभावोऽयं मम लोकावलोकनं यद्वुपश्रुत्य रहसि चकर्त परमं तपः प्रत्यादिष्टं मया तत्र त्वयि कर्म विमोहिते तपो मे हृदयं साक्षादात्माहं तपसो नघ सृजामि तपसैवेदं ग्रसामि तपसा पुनः बिभर्मि तपसा विश्वं वीर्यं मे दुश्चरं तपः ब्रह्मोवाच भगवन् सर्वभूतानाम् अध्यक्षो अवस्थितो गुहां वेद हि अप्रतिर्बुद्धेन प्रज्ञानेन चिकीर्षितं तथापि नातमानस्य नातनातयनातितं परावरे यथा रूपे जानीयां ते त्वरूपिणः यतात्ममायायोगेन नानाशक्त्युपबृंहितं विलुम्पन् विसृजन् गृह्णन् बिभ्रद्धात्मानमात्मना क्रीडस्य मोघसङ्कल्प ऊर्णनाभिर्यतोर्नुते तथा तद्विषयां देहि मनीषां मयि माधव बहवच्चिक्षितमहं करवाणीह्यतन्त्रितः नेहमानः प्रजासर्गं बध्येयं यदनुग्रहात् यावत् सखासक्युरिवेशते कृतः प्रजाविसर्गे विभजामि भोजनम् अविक्लवस्ते परिकर्मणि स्थितो मामे समुन्नद्धमतो जमानिनः श्रीभगवानुवाच ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितं सरहस्यं तदङ्गं च गृहाणगदितं मया यावानहं यथा भावो यद्रूपगुणकर्मकः तथैव तत्त्वविज्ञानम् अस्तु ते मदनुग्रहात् இந்த இடத்துல இருந்து 4 ஸ்லோகங்கள் சதுஷ்லோகி பாகவதம்னு சொல்லுவாங்க. அகம் ஏவாசம் ஏவாக்ரே நான்யத்யத் சதசத்பரம் பஷ்சாதகம் யதேதச்ச யோ அவசிஷ்யேத சோஸ்ம்யஹம் ரிதேர்த்தம் யத் பிரதீயேத न प्रतीयेत चात्मनि तद्विद्याध्यात्मनो मायां यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावचेष्वणो प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् सर्वत्र सर्वथा एतन्मतं समातिष्ठ परमेन समाधिना भवान् कल्पविकल्पेषु न विमोह्यति कर्हिचित् श्रीशुक उवाच सम्प्रदिश्यैवमजनो जनानां परमेष्टिनं पश्यतस्तस्य तद्रूपम् आत्मनोऽन्यरुणद्धरिः अन्तर्हितेन्द्रियार्थाय हरये विहिताञ्जलिः सर्वभूतमयो विश्वं ससर्जेदं स पूर्ववत् प्रजापतिर्धर्मपतिः एकदा नियमान्यमान्
भद्रं प्रजानामन्विच्छन् आतिष्ठत् स्वार्थकाम्यया तं नारदः प्रियतमो रिक्ताधानामनुव्रतः शुश्रूषमानशीलेन प्रश्रयेण दमेन च मायां विविदिशन् विष्णोः मायेशस्य महामुनिः महाभागवतो राजन् पितरं पर्यतोषयत् तुष्टं निशाम्य पितरं लोकानां प्रपितामहं देवर्षिः परिपप्रच्छ भवान् यन्मानुपृच्छति तस्मायिदं भागवतं पुराणं दशलक्षणं प्रोक्तं भगवता प्राग प्रीतः पुत्राय भूतकृते नारद प्राह मुनये सरस्वत्यास्तटे नृप ध्यायते ब्रह्म परमं व्यासायामित तेजसे यदुथाहं त्वया पृष्टो वैराज्यात् पुरुषादिदं यतासि तत्वोपाख्यास्ये प्रश्नानन्यांश कृत्स्नशः इति श्रीमद्भागवतमहापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे नवमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।